नारायणस्तोत्रम् नमोऽस्वरूपाय नमो धर्मधराय च नमो अनन्तस्वरूपाय धर्म नमो धर्मधराय अनन्त च नमः स्थूलस्वरूपाय नमः सूक्ष्मस्वरूपिणे नमो, नमो अन्वयस्वरूपाय सर्वान्तर्यामिणे नमः नमो अक्षरस्वरूपाय नमो मुक्तात्मकाय ते नमो व्यूहस्वरूपाय नमः कालस्वरूपिणे नमः कृष्णादिरूपाय नमो हिरण्मयाय च नमो वैराजरूपाय नमो गोलोकवासिने नमो वैकुण्ठवासाय अव्याकृतवर्तिने नमो देवाय शान्ताय सूक्ष्मतत्वान्तरात्मने नमः कार्यस्वरूपाय नमः कारणरूपिणे नमो नारीस्वरूपाय नमो बीजप्रदायिने नमः पृथुस्वरूपाय नमः सलिलशायिने नमो अज्ञर्कस्वरूपाय नमो यज्ञमयाय च कृपां कुरु कृपानाथ जलात् स्थौल्यं विभावय कृपां कुरु कृपानाथ जलात् स्थौल्यं विभावय इतिलक्ष्मीनारायणीयतागतम नारायण नारायणस्त्र संपूर्ण